అందరికీ నమస్కారం. నా పేరు షణ్ముఖి. నేను ఇప్పుడు దక్షిణామూర్తి శ్లోకం చెప్పబోతున్నాను. ధ్యానం. ఓం మౌనం వ్యాఖ్యా ప్రకటిత పరబ్రహ్మతత్వం యువానం వర్షిష్టాంతివ సదృశిగణే రావృతం బ్రహ్మనిష్టైః ఆచార్యేంద్రం కరకలిత చిన్ముద్రమానందరూపం స్వాత్మారామం ముదితవదనం దక్షిణామూర్తిమీడే వటవిటపి సమీపే భూమిభాగే నిషన్నం सकलमुनिजनानाध्यानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि. चित्रं वटतरोर्मूले वृद्धाः शिष्याः गुरुर्युवा गुरुस्तु मौनं व्याख्यानां शिष्यास्तु छिन्नसंशयाः. गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः. ॐ नमः प्रणवार्गाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः. ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः. विश्वं दर्पणदृश्यमाननगरे तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्वोद्भूतं यदा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये. बीजस्यान्तरिवाङ्मूलो जगदिदं प्राग्निर्विकल्पं पुनः मायाकल्पितदेशकालकलन वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्र महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये. विश्वं दर्पणदृश्यमाननगरे तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्वोद्भूतं यदा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये. बीजस्यान्तरिवाङ्मूलो जगदिदं प्राग्निर्विकल्पं पुनः मायाकल्पितदेशकालकलन वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्र महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये. स्फुरणं सदात्मकमसत्कल्पदकं भासते साक्षात्तत्त्वमसीति वेदवचसा योगोदयत्याश्रितान् यत्साक्षात्करणात् भवेन्न पुरन वृत्तिर्भवाभोनिधो तस्मै श्रीगुरुमूर्तये नमः. इदं श्रीदक्षिणामूर्तये. नानाचित्रघटोरस्थितमः दीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति
तमेव भान्तमनुबाध्येत्यस्य मस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये अहं प्राणमप्रेन्द्रियाण्यपि चलं बुद्धिं च शून्यं विदुः श्रीबालाङ्गजडोपमास्त्वहमिति भ्रान्ताभ्रुसंवादिनः मायाशक्तिविलासकल्पितमः व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दु सदृशो मायासमाच्छादनात् सन्मात्रः करणोपसंहरणतो यो भूत्सुद्धः पुमान् प्रागस्वाप्समिति प्रबोधसमये यप्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये यादिष्वपि जाग्रदादिषु तदा सर्वास्वस्थास्वपि व्यावृत्तास्वनुवर्तमानमहमित्यन्तःस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतं यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामिसम्बन्धतः शिष्याचार्यतया तदैव पितृपुत्र्यात्मनभेदतः स्वप्ने जागृति वाय एष पुरुषो मायापरिभ्रामितः तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये ब्रह्मस्य नलो निरोम्बरमः महानान्दो सुपुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्यष्टकं नान्यत्किञ्चन विद्यते विमुसतां यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये त्वमिति श्रुतीकृतमिदं यस्मादमुस्मिन् स्तवे तेनास्य श्रवणार्थदर्थमनन ध्यानाश्च संकीर्तनात् सर्वात्ममहाविभूतिसहितं स्यादीश्वरस्वं स्वतः सिद्धेस्तत्पुरनरस्तदा परिणतं चैश्वर्यमव्याहतम् इति श्रीमच्छङ्कराचार्यविरचित दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्।